प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं मृदुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रत्नाङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयां गदशोभमानां पुण्ड्रेषु चापकुसुमेषु स्मृणीर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयं पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यम् प्रातस्तु वे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवजां विश्वस्वसृष्टिविलयस्थितिहेतुभूता विश्वेश्वरीं निगमवाग्मन सातिदूरा प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यस्सोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् श्रीललिताम्बिकायै नमः। श्रीललिताम्बिकायै नमः। श्रीललिताम्बिका